नमो नमः। अस्यां संस्कृत ईपीजी पाठशालायां भवतां भवतीनां च समेषां हार्दं स्वागतम्। अहं बिहारीलाल शर्मा नवदिल्लीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य ज्योतिष विभागे आचार्योऽस्मि। अद्य वयं ज्योतिषशास्त्रस्योद्भवो विकासश्च इत्यस्मिन् विषये ज्योतिषशास्त्रस्य सिद्धान्तस्कन्धस्य विकासक्रमः इति विषयम् अधिकृत्य पठिष्यामः। अस्य पाठ्यांशस्य कानिचित् पाठ्यांशतत्त्वानि वर्तन्ते। तानि च सिद्धान्तस्कन्धस्य लक्षणं, ज्योतिषे सिद्धान्तस्कन्धस्य महत्त्वं, ज्योतिषशास्त्रस्य सिद्धान्तस्कन्धस्य विविधाः विभागाः, तेषां विकासक्रमश्च, समेषां सिद्धान्तानां सामान्यपरिचयः। एतानि सन्ति पाठ्यांशतत्त्वानि। वस्तुतः वैदिक साहित्ये वेदांग ज्योतिषे च यह ज्योतिष विषयः संप्रस्तुतः स तत्कालीन दृष्ट्या तु पर्याप्तः आसीत्, किन्तु ग्रहाणां स्पष्ट गतिस्थिति बोधनाय न अलम् आसीत्। शक पूर्व पंचम शतकात् आरभ्य शकानंतर षोडश शतक पर्यन्तं भारतीय ज्योतिष शास्त्र विकासस्य मध्यम कालः उच्यते। अस्मिन् काले ग्रहाणां मध्यम गतिः, स्पष्ट स्थितिः, दिग्देश काल विवेचनम, ग्रहाणां युतिः, ग्रह नक्षत्राणाम् उदयास्त विचारः, चंद्र शृंगोन्नतिः, उल्कापातः, भूस्थितिः, मानानि चेत्यादिकानां विषये कतिपय सिद्धान्ताः निरूपिताः। अतः कालोऽयं सिद्धान्तकाल संज्ञया व्यवह्रियते। अस्मिन् काले ज्योतिषस्य होरा ताजिक मुहूर्तादि विषये अपि केचन सिद्धान्ताः प्रतिपादिताः व्याख्याताश्च, किन्तु अस्य कालस्य सिद्धान्त संज्ञया अविधानं प्राधान्येन भवति। सिद्धान्तकालः सिद्धान्त प्रतिपादन काल, सिद्धान्त व्याख्यान कालेति भेदद्वयेन पूर्वोत्तर भागे विभक्तो जातः। सिद्धान्त प्रतिपादन कालः सूर्य सिद्धान्तम् आरभ्य ब्रह्मगुप्त पर्यन्तं प्रचलति। तदनन्तरं जयसिंह पर्यन्तं सिद्धान्त व्याख्यान कालः प्रचलति। यद्यपि व्याख्यान काले अपि अनेके सिद्धान्त विषयकाः मौलिक ग्रन्थाः विरचिताः, तथापि कालेऽस्मिन् पूर्वरचितानां सिद्धान्त ग्रन्थानां व्याख्या आधिक्येन कृता। मौलिक ग्रन्थानाम् अपेक्षया टीकादयः आधिक्येन सम्पादिताः। अत एव कालोऽयं सिद्धान्त व्याख्यान कालः उच्यते। सिद्धान्त ग्रन्थेषु आर्षत्वेन ख्यातं श्री सूर्य मयासुर संवाद रूपं सूर्य सिद्धान्तमेव वयं प्राथम्येन जानीमः, किन्तु ग्रन्थस्यास्य मौलिक रूपं किम् आसीत् इति विषये वयं नैव जानीमः। सम्प्रति यो ग्रन्थः तन्नाम्ना ज्ञायते प्राप्यते वा स तु निश्चयमेव केनचित् परवर्तिना विदुषा पूर्व सिद्धान्तम् आधारीकृत्य प्रणीतः इति स्पष्टीभवति। केचित् तु सूर्यो नाम कश्चन ऋषिः आसीदिति मन्यन्ते। वराहमिहिरो यं सूर्य सिद्धान्तं पंच सिद्धान्तिकायां समुपस्थापयति, यानि च सूर्य सिद्धान्त संबद्धानि वचनानि भट्टोत्पलः स्वबृहत् संहिता टीकायाम् उद्धरति, तेषाम् इदानीं समुपलब्धे सूर्य सिद्धान्ते दर्शनं न भवति। अतो विद्वांसः मन्यन्ते यत् ग्रन्थोऽयं मूल सिद्धान्तानुवादः एव वर्तते। सूर्य सिद्धान्तः कियत् प्राचीन ग्रन्थः इत्यपेक्षायाम् उच्यते यत् अधुना उपलभ्यमानः ब्राह्ममिहिर स्मृतश्च सूर्य सिद्धान्तः वेदांग ज्योतिष कालात् नैव प्राचीनतरः इति तु स्पष्टमस्ति। वेदांग ज्योतिषे वर्षादिमानं त्रुटिपूर्णम् आसीत्। वेदांग ज्योतिषे उक्तं यत् 95 वर्षेषु 38 अधिमासाः जायन्ते, किन्तु तेषां संख्या 35 एव अभीष्टा अस्ति। अन्यथा शतत्रय वर्षे ऋतुत्रयस्य अंतरं घटते यच्च अभीष्टं नास्ति। वेदांग ज्योतिष गतानां एतादृशानां दोषाणां
अपसारणाय सूक्ष्म चिंतनम प्रारब्धम तस्यैव फलम सूर्य सिद्धांत इति ग्रंथोऽस्ति। पितामह रोमक पुलिस वसिष्ठादि प्रोक्तानि मतान्यपि सूर्य सिद्धांताद् आधिक्येन भिन्नानि न सन्ति। एवमेव गर्ग कश्यप नारदादि प्रोक्तानि ज्योतिष विषयक मतानि सूर्य सिद्धांतमेव अनुसरन्ति। ज्योतिष शास्त्रस्य त्रिषु स्कन्धेषु विभाजनं स्पष्टतया वराहमिहिरेण कृतं। यथा ज्योतिष शास्त्रम् अनेक भेद विषयं स्कन्धत्रयाधिष्ठितं तत्कार्त्स्नयोपनयस्य नाम मुनिभिः संकीर्त्यते संहिता। स्कन्धेऽस्मिन् गणितेन या ग्रहगतिस्तन्त्रा विधानस्त्वसौ होरा अन्यो अङ्गविनिश्चयश्च कथितः स्कन्धतृतीयोऽपरः इति। यस्मिन् शास्त्रे अनेके भेदाः विषयत्वेन गृहीताः स्कन्धत्रयेण सिद्धान्तसंहिता होराख्येन समन्वितं च यच्छास्त्रं तज्ज्योतिषम् इत्युच्यते। ज्योतिषशास्त्रस्य निरवशेषेण कथनं यस्मिन् शास्त्रे क्रियते तच्छास्त्रं संहिता उच्यते मुनिभिः। भगवता गर्गेण उक्तं गणितं जातकं शाखां यो वेत्ति द्विजपुङ्गवः त्रिस्कन्धो विनिर्दिष्टः संहिता पारगश्च सः। अस्मिन् ज्योतिष शास्त्रे ग्रहाणाम् आदित्यादीनां य गति प्रतिराशौ संचरणमिति सा येन ज्ञायते तद् गणितमुच्यते। तस्य च नामान्तरं तन्त्रमिति वर्तते। प्रतिष्ठा यात्रा विवाहादीनां लग्नग्रहवशेन च शुभाशुभ फलं येन निश्चीयते स होरास्कन्धः उच्यते। अपरः तृतीयः स्कन्धः शाखाख्य उच्यते। तदत्र वयं यथा ज्ञानं ज्योतिष सिद्धांत स्कन्धस्य विवेचनं कुर्मः। इदं तु पूर्वम् एव अस्माभिः उक्तं यत् ज्योतिषस्य ग्रहगति इत्यादि विचारको भागः सिद्धान्तपदेनुच्यते। सूर्यसिद्धान्ते विवेच्य विषयाः सन्ति मध्यमाधिकारः, स्पष्टाधिकारः, दिग्देशकालेति त्रिप्रश्नाधिकारः, ग्रहणाधिकारः, छेद्यकाधिकारः, ग्रहयुत्यधिकारः, भग्रहयुत्यधिकारः, उदयास्ताधिकारः, चन्द्रशृङ्गोन्नत्यधिकारः, पाताधिकारः, भूगोलाध्यायः, मानाध्यायश्चेति। गण्यते संख्यायते ग्रहगत्यादिकं येन तद् गणितं सिद्धान्तस्य स्वरूपं विविच्यते। यथा व्यक्ताव्यक्तभगोलवासनमयः सिद्धान्तः। यथा वा यत्र कल्पादेः ग्रहानयनं स सिद्धान्त इति। यत्र च युगवर्षायन ऋतुमासपक्षाहोरात्र याम मुहूर्त नाड़ी विनाड़ी प्राणत्रुट्यादीनां सौरचान्द्रादि मासानां च विवेको भवति स सिद्धान्तपदवाच्य इति। सिद्धान्तस्य लक्षणं विविध ज्योतिष ग्रन्थेषु वर्णितमस्ति। यथा सिद्धांत शिरोमणौ मध्यमाधिकारे त्रुट्यादि प्रलयांत काल कलना मान प्रभेद क्रमात् चारश्च दुसदां द्विधा च गणितं प्रश्नास्तथा सोत्तराः भूधिषण्यग्रह संस्थितेश्च कथनं यन्त्रादि यत्रोच्यते सिद्धान्तः स उदाहृतोऽत्र गणितस्कन्ध प्रबन्धे बुधैः। त्रुट्यारभ्य प्रलय पर्यन्तं कालस्य गणना यत्र क्रियते अर्थात् नवधा कालमानानि यत्र वर्ण्यन्ते ग्रहाणां चारः व्यक्ताव्यक्तरूपं द्विविधा गणितम् उत्तरसहितः दिग्देशकाल प्रश्नाः यत्र विविच्यन्ते भूमेः नक्षत्राणां ग्रहाणां च कथनं वेदयन्त्राणां कथनं च यत्र क्रियते गणितस्कन्ध प्रबन्धने विद्वद्भिः स सिद्धान्तसंज्ञया अभिहितो अस्ति। सिद्धान्तस्कन्धोऽयं मूलतः ग्रहगणितगोलभेदेन विचारितो दृश्यते। ज्योतिर्विदः सिद्धान्तमपि द्विविधं मन्यन्ते प्राचीनम् अर्वाचीनं चेति। उभयत्र पंचसिद्धान्तः सन्ति तदेव उच्यते प्राचीन सिद्धांत पंचकम अर्वाचीन सिद्धांत पंचकम चेत। प्राचीन सिद्धांत पंचके ब्राह्ममिहिरेण पंच सिद्धांतिकायां विविक्ताः
सूर्य पितामह रोमक पुलिस वशिष्ठ सिद्धान्तः आगच्छन्ति। अर्वाचीन सिद्धांत पंचके सूर्य सोम वशिष्ठ रोमस ब्रह्म सिद्धान्तः आगच्छन्ति। सूर्य वशिष्ठयोः उभयत्र नाम साम्येऽपि सिद्धांत भेदेन पृथक् निर्देशः कृतः। प्राचीन सिद्धांत पंचकस्य पृथक् ग्रन्थाः सम्प्रति नैव उपलभ्यन्ते। केवलं तेषां कृते पंच सिद्धान्तिका एव आधारत्वेन गृह्यते। अर्वाचीन सिद्धांत पंचकस्य पृथक् ग्रन्थाः सम्प्रति प्राप्यन्ते। सिद्धान्तस्य भेदः तालिका माध्यमेन रेखाचित्रेण वा सम्यक्तया ज्ञातुं शक्यते। सिद्धान्तस्य प्राचीनार्वाचीन रूपो भेदः वर्षमानं ग्रहगतिमानं च आश्रित्य प्रवृत्तो भवति। अथ च समेषां सिद्धान्तानां वर्णनं क्रियमाणमस्ति। प्राचीन सिद्धान्त पंचकम्। प्राचीनाः पंचसिद्धान्ताः ब्राह्ममिहिरकृते पंचसिद्धान्तिका ग्रन्थे विवरणिताः सन्ति। तत्र उक्तमस्ति पौलिश रोमक वासिष्ठ सौर पैतामहास्तु पंच सिद्धान्ताः पंचभ्यो द्वौ आद्यौ व्याख्यातौ लाटदेवेन। एतान् सिद्धान्तान् अधिकृत्य स कथयति पौलिश कृतः स्फुटो असौ तस्यासन्नस्तु रोमकः प्रोक्ताः स्पष्टतरः सावित्रः परिशेषौ दूरविभ्रष्टौ। अर्थात पौलिश कृतः सिद्धान्तः स्पष्टः आसीत्, तेन दृक् प्रतीतिः स्पष्टतया भवितुं शक्यते स्म। रोमक सिद्धान्तः ततोपि प्राचीनः आसीत्। पैतामह वासिष्ठौ तु नितान्त प्राचीनौ यदनुसारं विहित गणितेन ग्रहादीनां स्थितिः स्पष्टरूपेण नैव ज्ञातुं शक्यते स्म। अन्यच्चोक्तमस्ति पैतामहं च सौरं च वासिष्ठं पौलिशं तथा रोमकं चेति गणितं पंचकं परमाद्भुतम्। पितामह सिद्धान्तः। सिद्धान्तस्यास्य विषये उक्तमस्ति वेदैः सह समुद्भूतं वेदचक्षुः सनातनं रहस्यं वेद मध्यस्थं स्मृतवान् यत्पितामहः। तेन पैतामहं ज्ञानम् आद्यं तच्छ्रुतिसम्मतं तेन दत्तं स्वपुत्राय वसिष्ठाय महात्मने। पितामह श्रुतिसम्मतं ज्योतिष संबंधी ज्ञानं प्राप्य स्वपुत्र वसिष्ठस्य कृते प्रदत्तवान्। पंच सिद्धांतिका ग्रंथे पितामह सिद्धान्तस्य विवेचनं कृतमस्ति। एतत् सिद्धान्तानुसारं रविशशिनोः पंचवर्षाणि युगं भवति। 30 मासै अधिमासो भवति। अह्नां त्रिषष्ठ्या अवमः क्षयदिनं भवति। अहर्गणानयन विधि वर्णितो अस्ति तत्र यथा द्यूनं सकेन्द्रकालं पंचविरुद्धृत्य शेषवर्षाणां द्युमणं माघशिताद्यं कुर्याद्युगणं तदन्न युदयात्। शकेन्द्र काले द्वौ ऋणीकृत्य शिष्टे पंचभी भागः देयः। शेष वर्षाणाम् अहर्गणं माघ शुक्ल प्रतिपदातः कुर्यात् तथा तस्मिन् दिने अहर्गणमानं सूर्योदयात् भवतीत्यर्थः। अत्र शककाल इति ग्रहणेन एतन्नावधेयं यत् सिद्धान्तोऽयं ततः अनन्तरवर्ती वर्तते। वराहमिहिरस्य इयं व्यवस्था अहर्गणानयन सौकर्याय कृता अस्ति। तिथि नक्षत्रादीनाम् आनयन प्रकारो वर्णितः। तत्र शैकषष्ठ्यंशे गणे तिथिर्ममारकं नवाहते क्षेयर्केः दिग्रसभागै सप्तभिरूनं शशिभं धनिष्ठाद्यं। पंचसिद्धान्तिकायां स्वैकषष्ठ्यंश सहिते अहर्गणे तिथिः भवति। अहर्गणे नवसंख्या गुणने कृते द्वादशाधिकषट्शतम् इत्यनेन विभक्ते सति धनिष्ठाद्यं रविभं भवति। तच्च सप्तसंख्याभिः ऊने सति चंद्रभं मन्यते। इत्थं हि पितामह सिद्धान्ते वेदांग ज्योतिषवत् वर्णनं प्राप्यते। पितामह सिद्धांत वेदांग ज्योतिषयोः केचन विषयाः समानरूपेण वर्णिताः सन्ति।
यथा युगस्य पंच संवत्सरात्मकत्वम् अहर्गणानयनम नक्षत्राणां धनिष्ठादिमानं तिथि नक्षत्रादिमान आनयन प्रकारश्चेति। सम्प्रति त्रयः ब्रह्म सिद्धान्ताः प्रचलिताः सन्ति। ब्रह्मगुप्त प्रोक्तः ब्रह्म सिद्धान्तः, साकल्योक्तः ब्रह्म सिद्धान्तः, विष्णुधर्मोत्तर पुराणे प्रोक्तः ब्रह्म सिद्धान्तः। त्रिषु एतेषु ब्रह्मगुप्त प्रोक्ताः ब्रह्म सिद्धान्तः प्राचीनो अस्ति। वासिष्ठ सिद्धान्तः। वासिष्ठं च वसिष्ठेन पुत्राय प्रतिपादितं पराशराय तेनाथ मुनिभ्य कृत विस्तृतम्। वसिष्ठो ब्रह्मता प्राप्तं यज्ज्ञानं पराशराय उक्तवान् तदेव वसिष्ठ सिद्धान्तः उच्यते। वराहमिहिरः सिद्धान्तमिमं दूरविभ्रष्टं मन्यते। पंच सिद्धान्तिका ग्रन्थे एतत् सम्बद्धाः 10 कारिकाः सन्ति। अत्रापि पितामह सिद्धान्ते इव चंद्र सूर्यौ एव गत्यनुसारं विवेचितौ स्तः। सिद्धान्ते अस्मिन् विहिता तिथि नक्षत्रायन पद्धति आधुनिक पद्धतेः अपेक्षया विलक्षणा अस्ति। अस्मिन् सिद्धान्ते दिनमानापेक्षया छाया विचारः आधिक्येन निरूपितो अस्ति। वासिष्ठ सिद्धान्तः प्राचीन नवीन भेदेन द्विविधः अस्ति। यथा अस्माभिः रेखाचित्रे प्रतिपादितं पूर्वं द्वयोः भेदयोः आद्याः पंच सिद्धान्तिका ग्रन्थे ब्राह्ममिहिरेण प्राचीन सिद्धान्तत्वेन वर्णितः, अपरस्तु लाटदेवात् सूर्यचंद्र मध्यादीन् प्राचीन वासिष्ठ सिद्धांताद युगादीन आर्यभट्टाच्च मंदोच्च परिधि पात स्पष्टीकरणादीनि गृहीत्वा विष्णुचंद्रेण व्याख्याताः अस्ति। रोमक सिद्धान्तः। रोमक सिद्धांत विषय उक्तम अस्ति। रोमकं रोमकायोक्तं मया यवन जातिषु जातेन ब्राह्मणः शापात् तथा दुर्यवनस्य च रोमके नगरे तच्च रोमकेण च विस्तृतम् इति। नारायणेन यत् सूर्याय समुक्तं तदेव रहस्यं ब्रह्मणः शापाद् यवन जातिषु जातेन सूर्येण रोमकाय उपादिष्टं यच्च रोमकेण रोमक नगरे विस्तारीकृतं तदेव मौलिकः रोमक सिद्धान्तः। रोमक सिद्धान्तः पंच सिद्धांतिका ग्रंथे विस्तृत रूपेण व्याख्याताः। रोमक सिद्धान्तोऽपि प्राचीन अर्वाचीन भेदेन द्विविधः। प्राचीन रोमक सिद्धान्तः वराहमिहिरेण पंच सिद्धांतिका ग्रंथे वर्णितः। नवीनस्तु श्रीशेन संगृहीतत्वेन ब्रह्मगुप्तेन विवर्णित इति। पंच सिद्धांतिका ग्रंथे प्रथमाध्यायस्य अष्टम नवम दशम श्लोकेषु रोमक सिद्धांतानुसारम् अहर्गण साधनं कृतमस्ति। पंचदशतमे श्लोके अधिमास तिथि क्षय वर्णनं कृतमस्ति। अष्टमे अध्याये 18 श्लोकाः सन्ति। सम्पूर्णे अध्याये रोमक सिद्धांत विषयाः प्रतिपादिताः सन्ति। सूर्यचन्द्रमसोः साधनं तयोः स्पष्टीकरणं सूर्यचन्द्रग्रहणानयनं च विविक्तानि सन्ति। अष्टमाध्यायस्य प्रथम आर्यायां रोमक सिद्धांतानुसारं सूर्य साधनं कृतमस्ति। रोमक सूर्योद्युगणात् खतिथिघ्नात् पंचवर्त परिहीनात् सप्ताष्टक सप्तकृतेन्द्रियोद्धृतात् मध्यमार्काः सह अहर्गणे सार्धैकशतमित्यस्य गुणने सति तत्र पंचषष्ठी ऋणीकृत्य शिष्टे षडशीत्युत्तर सप्तशताधिक चतुपञ्चाशत्सहस्रम् इत्यस्य भागकरणे सति सूर्यः स्पष्टी भवति। विविध सिद्धांतानुसारं वर्षमानं तालिका माध्यमेन अत्र ज्ञातुं शक्यते। पौलिश सिद्धान्ताः। पौलिश सिद्धांत विषये उक्तमस्ति। पौलिशं पुलिशेनोक्तं गर्गादि मुनिषु ध्रुवम् पाराशरं ज्ञानं पुलिस नामकेन मुनिना गर्गादिभ्यः ऋषिभ्यः उक्तं तदेव पौलिश गणितम् उच्यते। पंच सिद्धांतिकाकारेण पौलिश सिद्धान्तः
स्पष्टरूपेण मन्यते। सिद्धान्तोऽयं पञ्चसिद्धान्तिका ग्रन्थे बहुत्र व्याख्यातः अस्ति। भौमादिग्रहाणां गतिः स्थितिस्तु पौलिस्सिद्धान्तानुसारं नैव वर्णिता, किन्तु कासुचित् कारिकासु ग्रहाणां वक्रत्वं मार्गत्वम् उदयास्तत्त्वं च वर्णितं। तत्र रोमक पौलिस सिद्धान्तयोः अहर्गणे साम्यं दृश्यते। अस्मिन् सिद्धान्ते सूर्यचन्द्रातिरिक्त ग्रहाणामपि वक्रत्वादिनिर्देशः कृतः अस्ति। अस्मिन् सिद्धान्ते सूर्यचन्द्रातिरिक्त ग्रहाणामपि वक्रत्वादिनिर्देशः कृतो अस्ति। अत्र पलभातः चरखण्डानयनं चरखण्डतो दिनमानानयनं च निर्दिष्टमस्ति। देशान्तरविवेचनम् अपि कृतमस्ति। तिथि नक्षत्रानयन पद्धति वर्तमान पद्धतिरिव वर्णिता अस्ति। करण निरूपणं कृतमस्ति सिद्धान्ते अस्मिन्। वराहमिहिरस्य साक्ष्येण ज्ञायते यत् पौलिश सिद्धान्तः लाटदेवेन व्याख्यातः। भट्टोत्पलः अपि बृहत्संहिता टीकायां पौलिश सिद्धान्त संबद्धानि कानिचित् पद्यानि समुद्धरति। तत्र भगणमानादि विषयाः निरूपिताः। अल्बेरुनिः सप्तदशाधिकसहस्रं ख्रीष्टाब्दारभ्य त्रिंशदधिकसहस्रं ख्रीष्टाब्दपर्यन्तं भारते अवात्सीत्। स कथयति यत् पौलिशो हि सिद्धान्तः पौलसाख्येन यवनेन प्रणीतः, पश्चात् भारते आगता सिद्धान्तोऽयमिति। अन्यदुच्यते यत् हितारकस्य अनेकेषु शिष्येषु पौलुसोऽप्येकः आसीत्, यस्य अनुवर्तिनो जनाः इदानीं पोलेण्ड देशे निवसन्ति। ते हि सम्प्रति पौलिश शब्देनैव ज्ञायन्ते। यत्किमपि स्यात्, किन्तु एतत् निश्चयेन वक्तुं शक्यते यत् पौलिश रोमक सिद्धान्तौ प्रायः समदेशिकौ समकालिकौ च वर्तेते। एतदपि मन्यते यत् गर्गो मुनिः पौलिशादिदं शास्त्रम् अधीत्य भारते प्रचारितवान्। सूर्यसिद्धान्तः। सूर्यसिद्धान्त विषये उक्तमस्ति, अंशावतरणे विष्णुः यदा ब्रह्माणम् आदिशत् स नाभिकमलोद्भूतं वेदैः सह चतुर्भुजम् ब्रह्मज्ञानमयं वेदम् अस्मै सन्दिश्य स प्रभुः मामप्यादिष्टवान् सृष्टिनिमित्तं कालसिद्धये। चक्षुर्भूतं तदा मह्यं संददौ ज्ञानमुत्तमम् तत्सौरमिति विख्यातं गणितं परमाद्भुतम्। पंचसिद्धान्तिका ग्रन्थे सूर्यसिद्धान्तः स्पष्टतर सिद्धान्तत्वेन गृहीतो अस्ति। सूर्यसिद्धान्तः यत्र तत्र त्रिविधः स्मर्यते। तत्र प्रथमः पैतामहः वासिष्ठसमकालिकः, द्वितीयः ब्राह्ममिहिरेण पंचसिद्धान्तिका ग्रन्थे विस्तृतरूपेण व्याख्याताः, तृतीयश्च अर्वाचीनः सूर्यसिद्धान्त नामके ग्रन्थे प्रस्तुतः। तत्र आद्य विषय उचितं ज्ञानं नैव प्राप्यते। ज्योतिषशास्त्रे सूर्यस्य यत्र तत्र स्तुतिः कृता अस्ति, किन्तु स ज्योतिषामधिपतित्वेन सिद्धान्त प्रवक्तृत्वेन वा गृहीता इति नैव निश्चयीकर्तुं शक्यते। यथोच्यते यत् भगवान् विष्णुः अंशावतारकाले सृष्ट्यादौ यत् कालचक्ररहस्यम् उपदिष्टवान् तदेव आदिभूतं सौरगणितम् इति मन्यते। यच्च सूर्यसिद्धान्तं पंचसिद्धान्तिकाकारः स्मरति स तस्यैव विकसत् रूपो अस्ति। सूर्यमयासुर संवाद रूपे ग्रन्थे यः सूर्यसिद्धान्तः समुपलभ्यते स तु तस्मादपि नवीनो मन्यते। ब्राह्मस्फुट सिद्धान्तकारः मयासुरमपि गणिताचार्येषु गणयति। सूर्यसिद्धान्तेन केवलं सूर्यचन्द्रमसोः एव गतिस्थित्यादिकं वर्णनं न कृतमस्ति, अपितु सर्वेषां ज्योतिषां ग्रह नक्षत्राणां गत्यादिकं निरूपितमस्ति। सिद्धान्तस्यास्य दृक्प्रतीति विषयता अस्य स्पष्टतरत्वे हेतुरस्ति। वराहमिहिरेण एव पंचसिद्धान्तिका ग्रन्थे उक्तञ्च यत् स्पष्टतरः अयं सिद्धान्तो अस्ति। पंचसिद्धान्तिका ग्रन्थानुसारम् अस्य सिद्धान्तस्य केचन पक्षाः उपस्थाप्यन्ते।
अधिमासानयनं वर्णितम् अस्ति यथा वर्षायुते धृतिघने नववसुगुणरसरसाः स्युरधिमासाः सावित्रे सर नवखेन्द्रियारणवासास्तिथि प्रलयाः। पंचसिद्धांतिकायां वर्षमानानयनं यथा एष निशारधेयवन्त्यां ताराग्रहणे अर्कसिद्धान्ते तत्रेन्दुपुत्रशुक्रौ तुल्यगतौ मध्यमार्केण। सूर्य सिद्धांतानुसारेण पंचषष्ट्यधिक त्रिशतं दिनानि पंचदश घट्याः एकत्रिंशत् फलानि त्रिंशत् विफलानि च एतन्मितं वर्षमानं वर्तते। मध्यरात्रितः युगारंभो भवति इति तत्र स्वीक्रियते। अर्वाचीन सिद्धांत पंचकम्। अर्वाचीन सिद्धांत पंचके सोम सिद्धांतमेकं त्यक्त्वा शिष्टानां चतुर्णां सिद्धांतानां वर्णनं पंच सिद्धांतिका ग्रंथे कृतमस्ति। अर्वाचीन सिद्धांतेषु सूर्यादि सिद्धांताः अत्र विवक्ष्यमाणाः सन्ति। ते पंच सिद्धांतिका ग्रंथोक्त सूर्यादि सिद्धांतेभ्यो भिन्नाः सन्ति। अतएव एते आधुनिक सिद्धांतेषु परिगण्यन्ते। आधुनिक सूर्य सिद्धांताः। आधुनिक सूर्य सिद्धांते चतुर्दश अधिकाराः सन्ति। मध्यमाधिकाराः, स्पष्टाधिकाराः, त्रिप्रश्नाधिकाराः, चंद्रग्रहणाधिकाराः, सूर्यग्रहणाधिकाराः, छेद्यकाधिकाराः, ग्रहयुत्याधिकाराः, भग्रहयुत्याधिकाराः, उदयास्ताधिकाराः, चंद्रसिंहोन्नत्याधिकाराः, पाताधिकाराः, भूगोलाध्यायाः, ज्योतिषोपनिषदाध्यायाः, मानाध्यायश्चेति। सर्वं च आहत्य अनुष्टुप् छन्दसः पंचशत संख्याकाः श्लोकाः सन्ति। मध्यमाधिकारे युगमानं कल्पमानं वा भगण भभ्रम चांद्रमासाधिमास क्षयमास सौरवर्ष ग्रह ध्रुव परम सारांशादि विषयाः निरूप्यन्ते। वस्तुतः मध्यमाधिकारे ग्रहाणां मध्यमस्थितेः वर्णनं कृतमस्ति। स्पष्टाधिकारे पातापकर्षणं मध्यम स्पष्ट ग्रहयोर्भेदे कारणं ज्यापिंड साधनम ग्रह सावनाहोरात्राश्वाः तिथि नक्षत्र योग साधनम करणानि चेत्यादिकाः विशिष्ट विषयाः प्रतिपादिताः सन्ति। त्रिप्रश्नाधिकारे स्फुटदिज्ञानं छायाकरणानयनम् अयनांशु साधनम् अयनांशु संस्कारः सममण्डले अर्के छायाज्ञानं लग्नानयनं दशम लग्नानयनं चेत्यादिकाः विषयाः विवरणिताः सन्ति। चंद्रग्रहणाधिकारे ग्रहण कालः ग्रहणे ग्रासानयनं स्पर्शादिकालाः ग्रासादिष्टकालश्च स्पष्टरूपेण विवरणिताः सन्ति। सूर्यग्रहणाधिकारे लंबन साधनं सकृत लंबनानयनं च वर्णिताः सन्ति। छेद्यकाधिकारे छेद्यक प्रयोजनं बलनादिवृत्तानां परिलेखः परिलेखे स्पर्शादि ज्ञानं च वर्णिताः सन्ति। ग्रहयुत्याधिकारे युतौ ग्रह साम्यं दृक्कर्मोपकरणं भूमौ ग्रहयुति दर्शन प्रकाराः युद्धे जित जैनोः लक्षणं युति साधन प्रयोजनं च विवरणिताः सन्ति। नक्षत्र ग्रहयुत्याधिकारे ग्रह नक्षत्रयोः युति साधनं कृतमस्ति। उदयास्ताधिकारे ग्रहाणां नक्षत्राणां च उदयास्त वर्णनं कृतमस्ति। चंद्रसिंहोन्नत्याधिकारे चंद्रस्य दृश्यादृश्यत्वं शुक्ले सूर्यास्तात् चंद्रास्तकालाः कृष्णे सूर्यास्तात् चंद्रोदय कालश्चेत्यादि विषयाणां वर्णनं कृतमस्ति। पाताधिकारे वैधृत व्यतिपातयोः लक्षणं पातस्याशुभत्वं पातस्वरूपं चंद्रगोलसन्धि ज्ञानं चेति विषयाः विवरणिताः सन्ति। भूगोलाध्याये भूस्थितिः पातालस्थितिः मेरुस्थितिः सूर्यकिरणानां मृदुत्वे तीक्ष्णत्वे च कारणं देवासुराहोरात्र व्यवस्था च वर्णिता सन्ति। ज्योतिषोपनिषदध्याये गोलरचना नियमः गोलरचनायाम् आधारवृत्तानि अहोरात्रवृत्तानि च विशिष्टतया वर्णितविषयाः सन्ति। मानाध्याये नवविधमानानि विवर्णितानि सन्ति। सोम सिद्धान्ताः।
चंद्रमसा शौनक ऋषये उपदिष्टाः तच्छिष्य प्रचारिताः सिद्धान्तः सोम सिद्धान्ता विधानेन अविधीयते। ग्रन्थोऽयं 10 संख्याकेषु अध्यायेषु विभक्तो अस्ति। अस्मिन् ग्रन्थे 35,000 संख्याकाः श्लोकाः सन्ति। ब्रह्मगुप्ताः स्वब्रह्मस्फुट सिद्धान्ते सोम सिद्धान्तं स्मरति। सिद्धान्त तत्व विवेककाराः कमलाकरः अधोलिखिते श्लोके सोम सिद्धान्तं स्मरति। ब्रह्मा प्राह च नारदाय हिमगूयच्छौनकायामलं माण्डव्याय वसिष्ठ संज्ञक मुनिः सूर्यो मया याहयत्। भगणमानाध्याये वर्णितमस्ति। वस्तुतस्तु सिद्धान्तोऽयं वर्तमान सूर्य सिद्धान्तेन सह साम्यं भजते। अतः सूर्य सिद्धान्तस्य वैशिष्ट्यम् एव अस्य सिद्धान्तस्य वैशिष्ट्यम् अस्ति। आधुनिक वासिष्ठ सिद्धान्तः। वासिष्ठ सिद्धान्तः सम्प्रति द्विविधः प्राप्यते। स्वरूप भेदेन एकस्मिन् वासिष्ठ सिद्धान्त ग्रन्थे 5 चतुर्नवति श्लोकाश्च वर्तन्ते। अयं ग्रन्थः कमलाकरेणापि वासिष्ठ माण्डव्य संवाद रूपेण स्मृतः। रङ्गनाथाचार्यः लघु वसिष्ठ सिद्धान्तं वृद्ध वसिष्ठ सिद्धान्तं च स्मरति। ग्रन्थोऽयम् अनुष्टुप् छन्दसि वर्तते। अन्यस्मिन् वसिष्ठ सिद्धान्त ग्रन्थे मध्यमाधिकार मात्रम् एव वर्णितम् अस्ति। आधुनिक रोमस सिद्धान्तः। रोमस सिद्धान्त विषये उच्यते यद् विष्णुः वसिष्ठाय रोमसाय च यद् ज्ञानम् उपदिष्टवान् तदेव रोमसेन व्याख्यातः रोमस सिद्धान्त नाम्ना प्रथितो अभवत्। लोमस ऋषिः पुराणेषु प्रसिद्धो अस्ति। रोमस सिद्धान्त ग्रन्थे 11 संख्याकाः अध्यायाः अनुष्टुप् वृत्ते रचिताः 74,000 श्लोकाश्च सन्ति। अयं सिद्धान्तः भगण नक्षत्र भ्रमणादि विषये सूर्य सिद्धान्तेन साकं साम्यं भजते। ब्रह्म सिद्धान्तः। ब्रह्म सिद्धान्तः शाकल्य ऋषिणा उक्तो अस्ति। ब्रह्म सिद्धान्ते 6 अध्यायाः 64,700 संख्याकाः श्लोकाः सन्ति। ब्रह्मा ज्योतिर्विषयकं यद् ज्ञानं नारदाय उपदिष्टवान् तदेव ब्रह्म सिद्धान्त रूपेण प्रथितः। अस्मिन् सिद्धान्ते गणितातिरिक्तं तिथिविशेष निर्णयादयो विषयाः वर्णिताः सन्ति। अत्र वर्णितम् अस्ति यत् ज्योतिषशास्त्रम् 8धा निर्गतम् अस्ति। एतच्च मत्तः शीतांशोः पुलस्त्याच्च विवस्वतः रोमकाच्च वसिष्ठाच्च गर्गादपि बृहस्पतेः 8धा निर्गतं शास्त्रम् एवं तत्र वर्णितम् अस्ति। इत्थं ये सिद्धान्ताः पूर्ववर्णिताः तेषां परम प्रमाणत्वेन सूर्य सिद्धान्तः एव विशिष्टतया वर्णितो अस्ति। ज्योतिषशास्त्रस्य सिद्धान्त स्कन्धः अतीव प्रौढो अस्ति। अन्यपि विशिष्टाः सिद्धान्ताः सन्ति। तान् अधिकृत्य विशिष्ट ज्योतिर्विद्भिः नैके ग्रन्थाः संरचिताः। तेषु आर्यभट्टस्य आर्यभट्टीयं, लल्लाचार्यस्य शिष्यधीवृद्धितन्तरं, ब्रह्मगुप्तस्य ब्रह्मस्फुट सिद्धान्तश्चेति मुख्याः सन्ति। अत्र विस्तरभयात् तेषामत्र विवरणं नोपस्थाप्यते। इत्थं ज्योतिषशास्त्रस्य सिद्धान्तस्कन्धस्य विकासक्रमः, अस्य सिद्धान्तस्य विविधाः सिद्धान्ताः, तेषां परिचयः, मुख्यत्वेन 5 सिद्धान्तानां परिचयः, तेषां विकासक्रमः अद्य मया अत्र उपस्थापिताः। अग्रिमे पाठ्यांशे वयं ज्योतिषशास्त्रस्य संहितास्कन्धस्य विकासक्रमः इति विषयम् अधिकृत्य पठिष्यामः। तावत्पर्यन्तं नमस्कारः, धन्यवादः।